श्रीलक्ष्मी द्वादश नाम स्तोत्रम्। श्रीदेवी प्रथमं नाम, द्वितीयम् अमृतोद्भवा, तृतीयं कमला प्रोक्ता, चतुर्थं चंद्रशोभना, पंचमं विष्णुपत्नी च, षष्ठं श्रीवैष्णवी तथा, सप्तमन्तो वरारोहा, अष्टमं हरिवल्लभा, नवमं शांगिणी प्रोक्ता, दशमं देवदेविका, एकादशं महालक्ष्मी, द्वादशं लोकसुंदरी। श्रीपद्मा कमला मुकुंद महिषी लक्ष्मी त्रिलोकेश्वरी, मां शेराब्दिसुता विरंचि जननी, विद्या सरोजासना, सर्वाभीष्टफलप्रदेति सततं, नामानि ये द्वादश प्रातः, शुद्धतराः पठन्त्यभिमतान्, सर्वान् लभन्ते शुभान्। भद्रलक्ष्मीस्तवं नित्यं पुण्यमेतच्छुभावहम्, काले स्नात्वापि कावेर्यां, जप श्रीवृक्षसन्निधौ। इत्येतत् गोस्पति प्रोक्तं, लक्ष्मी हृदयमुत्तमं, तौलौ स्नात्वा तु कावेर्यां, जपेत् श्रीवृक्षसन्निधौ। तौलौ सह्योद्भवा तीर्थे, श्रीरंगे स्नानमाचरन्, जपेत् तत्कमलास्तोत्रं, सर्वान् कामान् अवाप्नुयात्। ये यथा मां प्रपद्यन्ते, तास्तथैव भजाम्यहम्, मम वर्त्मानुवर्तन्ते, मनुष्याः पार्थ सर्वशः। तेषां सततयुक्तानां, भजतां प्रीतिपूर्वकं, ददामि बुद्धियोगं तं, येन मामुपयान्ति ते। तेषामेवानुकम्पार्थम् अहमज्ञानजं तमः, नाशयाम्यात्मभावस्थः, ज्ञानदीपेन भास्वता। अस्येषाना त्वमसि जगतः संश्रयन्ति मुकुन्दं, लक्ष्मीः पदमा जलधितनया, विष्णुपत्नीन्दिरेति। यन्नामानि श्रुतिपरिपणान्येवमावर्तयन्तो, नावर्तन्ते दुरितपवन प्रेरिते जन्मचक्रे। श्रीदेवी प्रथमं नाम, द्वितीयम् अमृतोद्भवा, तृतीयं कमला प्रोक्ता, चतुर्थं चंद्रशोभना, पंचमं विष्णुपत्नी च, षष्ठं श्रीवैष्णवी तथा, सप्तमन्तो वरारोहा, अष्टमं हरिवल्लभा, नवमं शांगिणी प्रोक्ता, दशमं देवदेविका, एकादशं महालक्ष्मी, द्वादशं लोकसुंदरी। श्रीपद्मा कमला मुकुंद महिषी लक्ष्मी त्रिलोकेश्वरी, मां शेराब्दिसुता विरंचि जननी, विद्या सरोजासना, सर्वाभीष्टफलप्रदेति सततं, नामानि ये द्वादश प्रातः, शुद्धतराः पठन्त्यभिमतान्, सर्वान् लभन्ते शुभान्। भद्रलक्ष्मीस्तवं नित्यं पुण्यमेतच्छुभावहम्, काले स्नात्वापि कावेर्यां, जप श्रीवृक्षसन्निधौ। इत्येतत् गोस्पति प्रोक्तं, लक्ष्मी हृदयमुत्तमं, तौलौ स्नात्वा तु कावेर्यां, जपेत् श्रीवृक्षसन्निधौ।
तौलौ सह्योद्भवा तीर्थे श्रीरंगे स्नानमाचरन् जपेत् तत्कमलास्तोत्रं सर्वान् कामान् अवाप्नुयात्। ये यथा मां प्रपद्यन्ते तास्तथैव भजाम्यहं। मम वर्त्मानुवर्तन्ते मनुष्याः पार्थ सर्वशः। तेषां सततयुक्तानां भजतां प्रीतिपूर्वकं ददामि बुद्धियोगं तं येन मामुपयान्ति ते। तेषामेवानुकम्पार्थम् अहमज्ञानजं तमः नाशयाम्यात्मभावस्थः ज्ञानदीपेन भास्वता। अस्येषाना त्वमसि जगतः संश्रयन्ति मुकुन्दं। लक्ष्मीः पदमा जलधितनया विष्णुपत्नीन्दिरेति। यन्नामानि श्रुतिपरिपणान्येवमावर्तयन्तो नावर्तन्ते दुरितपवन प्रेरिते जन्मचक्रे। श्रीदेवी प्रथमं नाम, द्वितीयम् अमृतोद्भवा, तृतीयं कमला प्रोक्ता, चतुर्थं चन्द्रशोभना, पंचमं विष्णुपत्नी च, षष्ठं श्रीवैष्णवी तथा, सप्तमं तु वरारोहा, अष्टमं हरिवल्लभा, नवमं शाङ्गिणी प्रोक्ता, दशमं देवदेविका, एकादशं महालक्ष्मीः, द्वादशं लोकसुन्दरी। श्रीपदमा कमला मुकुन्द महिषी लक्ष्मी त्रिलोकेश्वरी। माशेराब्धिसुता विरञ्चि जननी विद्या सरोजासना। सर्वाभीष्टफलप्रदेति सततं नामानि ये द्वादश प्रातः। शुद्धतराः पठन्त्यभिमतान् सर्वान् लभन्ते शुभान्। भद्रलक्ष्मीस्तवं नित्यं पुण्यमेतच्छुभावहं। काले स्नात्वापि कावेर्यां जप श्रीवृक्षसन्निधौ। इत्येतत् गोस्पति प्रोक्तं लक्ष्मी हृदयमुत्तमं। तौलौ स्नात्वा तु कावेर्यां जपेत् श्रीवृक्षसन्निधौ। तौलौ सह्योद्भवा तीर्थे श्रीरंगे स्नानमाचरन् जपेत् तत्कमलास्तोत्रं सर्वान् कामान् अवाप्नुयात्। ये यथा मां प्रपद्यन्ते तास्तथैव भजाम्यहं। मम वर्त्मानुवर्तन्ते मनुष्याः पार्थ सर्वशः। तेषां सततयुक्तानां भजतां प्रीतिपूर्वकं ददामि बुद्धियोगं तं येन मामुपयान्ति ते। तेषामेवानुकम्पार्थम् अहमज्ञानजं तमः नाशयाम्यात्मभावस्थः ज्ञानदीपेन भास्वता। अस्येषाना त्वमसि जगतः संश्रयन्ति मुकुन्दं। लक्ष्मीः पदमा जलधितनया विष्णुपत्नीन्दिरेति। यन्नामानि श्रुतिपरिपणान्येवमावर्तयन्तो नावर्तन्ते दुरितपवन प्रेरिते जन्मचक्रे। श्रीदेवी प्रथमं नाम, द्वितीयम् अमृतोद्भवा, तृतीयं कमला प्रोक्ता, चतुर्थं चन्द्रशोभना, पंचमं विष्णुपत्नी च, षष्ठं श्रीवैष्णवी तथा, सप्तमं तु वरारोहा, अष्टमं हरिवल्लभा,
नवमं शाङ्गिणी प्रोक्ता दशमं देवदेविका एकादशं महालक्ष्मीः द्वादशं लोकसुन्दरी श्रीपदमा कमला मुकुन्द महिषी लक्ष्मी त्रिलोकेश्वरी माशेराब्धिसुता विरञ्चि जननी विद्या सरोजासना सर्वाभीष्टफलप्रदेति सततं नामानि ये द्वादश प्रातः शुद्धतराः पठन्त्यभिमतान् सर्वान् लभन्ते शुभान् भद्रलक्ष्मीस्तवं नित्यं पुण्यमेतच्छुभावहं काले स्नात्वापि कावेर्यां जप श्रीवृक्षसन्निधौ इत्येतत् गोस्पति प्रोक्तं लक्ष्मी हृदयमुत्तमं तौलौ स्नात्वा तु कावेर्यां जपेत् श्रीवृक्षसन्निधौ तौलौ सह्योद्भवा तीर्थे श्रीरङ्गे स्नानमाचरन् जपेत् तत्कमलास्तोत्रं सर्वान् कामान् अवाप्नुयात् ये यथा मां प्रपद्यन्ते तास्तथैव भजाम्यहं मम वर्त्मानुवर्तन्ते मनुष्याः पार्थ सर्वशः तेषां सततयुक्तानां भजतां प्रीतिपूर्वकं ददामि बुद्धियोगं तं येन मामुपयान्ति ते तेषामेवानुकम्पार्थम् अहमज्ञानजं तमः नाशयाम्यात्मभावस्थः ज्ञानदीपेन भास्वता अस्येषाना त्वमसि जगतः संश्रयन्ति मुकुन्दं लक्ष्मीः पदमा जलधितनया विष्णुपत्नीन्दिरेति यन्नामानि श्रुतिपरिपणान्येवमावर्तयन्तो नावर्तन्ते दुरितपवन प्रेरिते जन्मचक्रे श्रीदेवी प्रथमं नाम द्वितीयम् अमृतोद्भवा तृतीयं कमला प्रोक्ता चतुर्थं चन्द्रशोभना पंचमं विष्णुपत्नी च षष्ठं श्रीवैष्णवी तथा सप्तमं तो वरारोहा अष्टमं हरिवल्लभा नवमं शाङ्गिणी प्रोक्ता दशमं देवदेविका एकादशं महालक्ष्मीः द्वादशं लोकसुन्दरी श्रीपदमा कमला मुकुन्द महिषी लक्ष्मी त्रिलोकेश्वरी माशेराब्धिसुता विरञ्चि जननी विद्या सरोजासना सर्वाभीष्टफलप्रदेति सततं नामानि ये द्वादश प्रातः शुद्धतराः पठन्त्यभिमतान् सर्वान् लभन्ते शुभान् भद्रलक्ष्मीस्तवं नित्यं पुण्यमेतच्छुभावहं काले स्नात्वापि कावेर्यां जप श्रीवृक्षसन्निधौ इत्येतत् गोस्पति प्रोक्तं लक्ष्मी हृदयमुत्तमं तौलौ स्नात्वा तु कावेर्यां जपेत् श्रीवृक्षसन्निधौ तौलौ सह्योद्भवा तीर्थे श्रीरङ्गे स्नानमाचरन् जपेत् तत्कमलास्तोत्रं सर्वान् कामान् अवाप्नुयात् ये यथा मां प्रपद्यन्ते तास्तथैव भजाम्यहं मम वर्त्मानुवर्तन्ते मनुष्याः पार्थ सर्वशः
तेषां सततयुक्तानां भजतां प्रीतिपूर्वकं ददामि बुद्धियोगं तं येन मामुपयान्ति ते तेषामेवानुकम्पार्थम् अहमज्ञानजं तमः नाशयाम्यात्मभावस्थः ज्ञानदीपेन भास्वता। अस्येषाना त्वमसि जगतः संश्रयन्ति मुकुन्दं लक्ष्मीः पदमा जलधितनया विष्णुपत्नीन्दिरेति यन्नामानि श्रुतिपरिपणान्येवमावर्तयन्तो नावर्तन्ते दुरितपवन प्रेरिते जन्मचक्रे। श्रीदेवी प्रथमं नाम द्वितीयम् अमृतोद्भवा तृतीयं कमला प्रोक्ता चतुर्थं चन्द्रशोभना पंचमं विष्णुपत्नी च षष्ठं श्रीवैष्णवी तथा सप्तमं तु वरारोहा अष्टमं हरिवल्लभा नवमं शाङ्गिणी प्रोक्ता दशमं देवदेविका एकादशं महालक्ष्मीः द्वादशं लोकसुन्दरी। श्रीपदमा कमला मुकुन्द महिषी लक्ष्मी त्रिलोकेश्वरी माशेराब्धिसुता विरञ्चि जननी विद्या सरोजासना सर्वाभीष्टफलप्रदेति सततं नामानि ये द्वादश प्रातः शुद्धतराः पठन्त्यभिमतान् सर्वान् लभन्ते शुभान्। भद्रलक्ष्मीस्तवं नित्यं पुण्यमेतच्छुभावहं काले स्नात्वापि कावेर्यां जप श्रीवृक्षसन्निधौ इत्येतत् गोस्पति प्रोक्तं लक्ष्मी हृदयमुत्तमं तौलौ स्नात्वा तु कावेर्यां जपेत् श्रीवृक्षसन्निधौ तौलौ सह्योद्भवा तीर्थे श्रीरङ्गे स्नानमाचरन् जपेत् तत्कमलास्तोत्रं सर्वान् कामान् अवाप्नुयात्। ये यथा मां प्रपद्यन्ते तास्तथैव भजाम्यहं मम वर्त्मानुवर्तन्ते मनुष्याः पार्थ सर्वशः तेषां सततयुक्तानां भजतां प्रीतिपूर्वकं ददामि बुद्धियोगं तं येन मामुपयान्ति ते तेषामेवानुकम्पार्थम् अहमज्ञानजं तमः नाशयाम्यात्मभावस्थः ज्ञानदीपेन भास्वता। अस्येषाना त्वमसि जगतः संश्रयन्ति मुकुन्दं लक्ष्मीः पदमा जलधितनया विष्णुपत्नीन्दिरेति यन्नामानि श्रुतिपरिपणान्येवमावर्तयन्तो नावर्तन्ते दुरितपवन प्रेरिते जन्मचक्रे। श्रीदेवी प्रथमं नाम द्वितीयम् अमृतोद्भवा तृतीयं कमला प्रोक्ता चतुर्थं चन्द्रशोभना पंचमं विष्णुपत्नी च षष्ठं श्रीवैष्णवी तथा सप्तमं तु वरारोहा अष्टमं हरिवल्लभा नवमं शाङ्गिणी प्रोक्ता दशमं देवदेविका एकादशं महालक्ष्मीः द्वादशं लोकसुन्दरी। श्रीपदमा कमला मुकुन्द महिषी लक्ष्मी त्रिलोकेश्वरी माशेराब्धिसुता विरञ्चि जननी विद्या सरोजासना
सर्वाभीष्टफलप्रदेति सततं नामानि ये 12 प्रातः शुद्धतराः पठन्त्यभिमतान् सर्वान् लभन्ते शुभान्। भद्रलक्ष्मीस्तवं नित्यं पुण्यमेतच्छुभावहं काले स्नात्वापि कावेर्यां जप श्रीवृक्षसन्निधौ। इत्येतत् गोस्पति प्रोक्तं लक्ष्मी हृदयमुत्तमं तौलौ स्नात्वा तु कावेर्यां जपेत् श्रीवृक्षसन्निधौ। तौलौ सह्योद्भवा तीर्थे श्रीरङ्गे स्नानमाचरन् जपेत् तत्कमलास्तोत्रं सर्वान् कामान् अवाप्नुयात्। ये यथा मां प्रपद्यन्ते तास्तथैव भजाम्यहं मम वर्त्मानुवर्तन्ते मनुष्याः पार्थ सर्वशः। तेषां सततयुक्तानां भजतां प्रीतिपूर्वकं ददामि बुद्धियोगं तं येन मामुपयान्ति ते। तेषामेवानुकम्पार्थम् अहमज्ञानजं तमः नाशयाम्यात्मभावस्थः ज्ञानदीपेन भास्वता। अस्येषाना त्वमसि जगतः संश्रयन्ति मुकुन्दं लक्ष्मीः पदमा जलधितनया विष्णुपत्नीन्दिरेति। यन्नामानि श्रुतिपरिपणान्येवमावर्तयन्तो नावर्तन्ते दुरितपवन प्रेरिते जन्मचक्रे। श्रीदेवी प्रथमं नाम द्वितीयम् अमृतोद्भवा तृतीयं कमला प्रोक्ता चतुर्थं चन्द्रशोभना पंचमं विष्णुपत्नी च षष्ठं श्रीवैष्णवी तथा सप्तमं तु वरारोहा अष्टमं हरिवल्लभा नवमं शाङ्गिणी प्रोक्ता दशमं देवदेविका एकादशं महालक्ष्मीः द्वादशं लोकसुन्दरी। श्रीपदमा कमला मुकुन्द महिषी लक्ष्मी त्रिलोकेश्वरी माशेराब्धिसुता विरञ्चि जननी विद्या सरोजासना सर्वाभीष्टफलप्रदेति सततं नामानि ये 12 प्रातः शुद्धतराः पठन्त्यभिमतान् सर्वान् लभन्ते शुभान्। भद्रलक्ष्मीस्तवं नित्यं पुण्यमेतच्छुभावहं काले स्नात्वापि कावेर्यां जप श्रीवृक्षसन्निधौ। इत्येतत् गोस्पति प्रोक्तं लक्ष्मी हृदयमुत्तमं तौलौ स्नात्वा तु कावेर्यां जपेत् श्रीवृक्षसन्निधौ। तौलौ सह्योद्भवा तीर्थे श्रीरङ्गे स्नानमाचरन् जपेत् तत्कमलास्तोत्रं सर्वान् कामान् अवाप्नुयात्। ये यथा मां प्रपद्यन्ते तास्तथैव भजाम्यहं मम वर्त्मानुवर्तन्ते मनुष्याः पार्थ सर्वशः। तेषां सततयुक्तानां भजतां प्रीतिपूर्वकं ददामि बुद्धियोगं तं येन मामुपयान्ति ते। तेषामेवानुकम्पार्थम् अहमज्ञानजं तमः नाशयाम्यात्मभावस्थः
ज्ञानदीपेन भास्वता अस्येषाना त्वमसि जगतः संश्रयन्ति मुकुन्दं लक्ष्मीः पदमा जलधितनया विष्णुपत्नीन्दिरेति यन्नामानि श्रुतिपरिपणान्येवमावर्तयन्तो नावर्तन्ते दुरितपवन प्रेरिते जन्मचक्रे श्रीदेवी प्रथमं नाम द्वितीयम् अमृतोद्भवा तृतीयं कमला प्रोक्ता चतुर्थं चन्द्रशोभना पंचमं विष्णुपत्नी च षष्ठं श्रीवैष्णवी तथा सप्तमं तो वरारोहा अष्टमं हरिवल्लभा नवमं शाङ्गिणी प्रोक्ता दशमं देवदेविका एकादशं महालक्ष्मीः द्वादशं लोकसुन्दरी श्रीपदमा कमला मुकुन्द महिषी लक्ष्मी त्रिलोकेश्वरी माशेराब्धिसुता विरञ्चि जननी विद्या सरोजासना सर्वाभीष्टफलप्रदेति सततं नामानि ये द्वादश प्रातः शुद्धतराः पठन्त्यभिमतान् सर्वान् लभन्ते शुभान् भद्रलक्ष्मीस्तवं नित्यं पुण्यमेतच्छुभावहं काले स्नात्वापि कावेर्यां जप श्रीवृक्षसन्निधौ इत्येतत् गोस्पति प्रोक्तं लक्ष्मी हृदयमुत्तमं तौलौ स्नात्वा तु कावेर्यां जपेत् श्रीवृक्षसन्निधौ तौलौ सह्योद्भवा तीर्थे श्रीरङ्गे स्नानमाचरन् जपेत् तत्कमलास्तोत्रं सर्वान् कामान् अवाप्नुयात् ये यथा मां प्रपद्यन्ते तास्तथैव भजाम्यहं मम वर्त्मानुवर्तन्ते मनुष्याः पार्थ सर्वशः तेषां सततयुक्तानां भजतां प्रीतिपूर्वकं ददामि बुद्धियोगं तं येन मामुपयान्ति ते तेषामेवानुकम्पार्थम् अहमज्ञानजं तमः नाशयाम्यात्मभावस्थः ज्ञानदीपेन भास्वता अस्येषाना त्वमसि जगतः संश्रयन्ति मुकुन्दं लक्ष्मीः पदमा जलधितनया विष्णुपत्नीन्दिरेति यन्नामानि श्रुतिपरिपणान्येवमावर्तयन्तो नावर्तन्ते दुरितपवन प्रेरिते जन्मचक्रे श्रीदेवी प्रथमं नाम द्वितीयम् अमृतोद्भवा तृतीयं कमला प्रोक्ता चतुर्थं चन्द्रशोभना पंचमं विष्णुपत्नी च षष्ठं श्रीवैष्णवी तथा सप्तमं तो वरारोहा अष्टमं हरिवल्लभा नवमं शाङ्गिणी प्रोक्ता दशमं देवदेविका एकादशं महालक्ष्मीः द्वादशं लोकसुन्दरी श्रीपदमा कमला मुकुन्द महिषी लक्ष्मी त्रिलोकेश्वरी माशेराब्धिसुता विरञ्चि जननी विद्या सरोजासना सर्वाभीष्टफलप्रदेति सततं नामानि ये द्वादश प्रातः शुद्धतराः पठन्त्यभिमतान् सर्वान् लभन्ते शुभान् भद्रलक्ष्मीस्तवं नित्यं पुण्यमेतच्छुभावहं
काले स्नात्वापि कावेर्यां जप श्रीवृक्षसन्निधौ इत्येतत् गोस्पति प्रोक्तं लक्ष्मी हृदयमुत्तमं तौलौ स्नात्वा तु कावेर्यां जपेत् श्रीवृक्षसन्निधौ तौलौ सह्योद्भवा तीर्थे श्रीरंगे स्नानमाचरन् जपेत् तत्कमलास्तोत्रं सर्वान् कामान् अवाप्नुयात्। ये यथा मां प्रपद्यन्ते तास्तथैव भजाम्यहं मम वर्त्मानुवर्तन्ते मनुष्याः पार्थ सर्वशः तेषां सततयुक्तानां भजतां प्रीतिपूर्वकं ददामि बुद्धियोगं तं येन मामुपयान्ति ते तेषामेवानुकम्पार्थम् अहमज्ञानजं तमः नाशयाम्यात्मभावस्थः ज्ञानदीपेन भास्वता। अस्येषाना त्वमसि जगतः संश्रयन्ति मुकुन्दं लक्ष्मीः पदमा जलधितनया विष्णुपत्नीन्दिरेति यन्नामानि श्रुतिपरिपणान्येवमावर्तयन्तो नावर्तन्ते दुरितपवन प्रेरिते जन्मचक्रे। श्रीदेवी प्रथमं नाम द्वितीयम् अमृतोद्भवा तृतीयं कमला प्रोक्ता चतुर्थं चन्द्रशोभना पंचमं विष्णुपत्नी च षष्ठं श्रीवैष्णवी तथा सप्तमं तु वरारोहा अष्टमं हरिवल्लभा नवमं शांगिणी प्रोक्ता दशमं देवदेविका एकादशं महालक्ष्मीः द्वादशं लोकसुन्दरी श्रीपदमा कमला मुकुन्द महिषी लक्ष्मी त्रिलोकेश्वरी माशेराब्धिसुता विरञ्चि जननी विद्या सरोजासना सर्वाभीष्टफलप्रदेति सततं नामानि ये द्वादश प्रातः शुद्धतराः पठन्त्यभिमतान् सर्वान् लभन्ते शुभान्। भद्रलक्ष्मीस्तवं नित्यं पुण्यमेतच्छुभावहं काले स्नात्वापि कावेर्यां जप श्रीवृक्षसन्निधौ इत्येतत् गोस्पति प्रोक्तं लक्ष्मी हृदयमुत्तमं तौलौ स्नात्वा तु कावेर्यां जपेत् श्रीवृक्षसन्निधौ तौलौ सह्योद्भवा तीर्थे श्रीरंगे स्नानमाचरन् जपेत् तत्कमलास्तोत्रं सर्वान् कामान् अवाप्नुयात्। ये यथा मां प्रपद्यन्ते तास्तथैव भजाम्यहं मम वर्त्मानुवर्तन्ते मनुष्याः पार्थ सर्वशः तेषां सततयुक्तानां भजतां प्रीतिपूर्वकं ददामि बुद्धियोगं तं येन मामुपयान्ति ते तेषामेवानुकम्पार्थम् अहमज्ञानजं तमः नाशयाम्यात्मभावस्थः ज्ञानदीपेन भास्वता। अस्येषाना त्वमसि जगतः संश्रयन्ति मुकुन्दं लक्ष्मीः पदमा जलधितनया विष्णुपत्नीन्दिरेति यन्नामानि श्रुतिपरिपणान्येवमावर्तयन्तो नावर्तन्ते दुरितपवन प्रेरिते जन्मचक्रे।